अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे अच्युतं केशवं सत्यभा माधवं श्रीधरं राधिकाराधितम् इन्दिरामन्दिरं चेतसा सुन्दरं देवकी नन्दनं नन्दजं सन्दधे विष्णवे जिष्णवे शङ्कने चक्रिणे रुक्मिणी राहिणे जानकी जानये वल्लवी वल्लवीवल्लभायार्चितायात्मने कंसविध्वंसिने वंसिने ते नमः कृष्णगोविन्द हे रामनारायण श्रीपते श्रीनिधे अच्युतानन्त हे माधवाधोक्षज द्रौपदी रक्षक राक्षसक्षोभितः सीतया शोभितो दण्डकारण्यभूपुण्यता कारणः लक्ष्मणो नान्वितो वानरै सेवितो अगस्त्यसम्पूजितो राघवः पातु मां केशिहाकंसहृद्वंसिका वाधकः पूतना सूरजा खेलनो, बालगोपालक पातु मां सर्वदा विद्युत्द्योतवत् प्रस्फुरद्वाससं प्रावृधं बोधवत् प्रोल्लसद्विग्रहम् वन्यया मालया शोभितोरुरस्थलं लोहिताङ्गिद्वयं वारिजाक्षं भजे कुञ्चितैः कुन्तलैभ्राजमानननं रत्नमौलिं लसत्कुण्डलं गण्ढयोः हारकेयूरकं कङ्कनाप्रोज्वलम् किङ्किणीमञ्जुलं श्यामलं तम्बजे अच्युतस्याष्टकं यः पटेधिष्ठदं प्रेमतः प्रत्यहं पूरुषः सस्पृहं पृत्ततः सुन्दरं कर्तृविश्वं भरक्तस्य सत्वरम्